महोदय। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। श्रीगुरुभ्यो नमः। श्रीकृष्णाय परमात्मने नमः। अथ दशमोऽध्यायः। श्रीभगवानुवाच पवनः पवतामस्मि, रामः शस्त्रभृतामहम्, झषाणां मकरश्चास्मि, स्रोतसामस्मि जानवी, सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन, अध्यात्मविद्या विद्यानां वादः प्रवदतामहम्, अक्षराणामकारोऽस्मि, द्वन्द्वः सामासिकस्य च, अहमेवाक्षयः कालः, धाताहं विश्वतो मुखः, मृत्युः सर्वहरश्चाहम्, उद्भवश्च भविष्यताम्, कीर्तिश्रीर्वाक् च नारीणां, स्मृतिर्मेधा धृतिः क्षमा, बृहत्साम तथा साम्नां, गायत्री छन्दसामहम्, मासानां मार्गशीर्षोऽहम्, ऋतूनां कुसुमाकरः, द्यूतं छलयतामस्मि, तेजस्तेजस्विनामहम्, जयोऽस्मि व्यवसायोऽस्मि, सत्त्वं सत्त्ववतामहम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। श्रीकृष्णार्पणमस्तु। धन्यवादः महोदय। महान् सन्तोषः भगिनी। सर्वेषां नमस्कारः। वयम् इदानीम् अन्वयरचनाविषये पठन्तः स्मः। गतवर्गे ह्यः वयं किञ्चित् दृष्टवन्तः। पाठः 20तमः पाठः। अस्तु, यत्र वयं त्यक्तवन्तः तस्मात् आरभ्य अग्रे वयं पठामः। गद्यात्मकवाक्यानाम् अन्वयरचनां वयं ज्ञातवन्तः। पुटसङ्ख्या 194 अभ्यासः अस्ति। तदनन्तरम् अग्रे लेखः अस्ति। गद्यात्मकवाक्यानाम् अन्वयरचनां वयं ज्ञातवन्तः, अभ्यासमपि वयं कृतवन्तः। अधुना पद्यानाम् अन्वयरचनां जानीम। यस्य कस्यापि पद्यस्य सम्पूर्णभावस्य अवगमनाय चत्वारः अंशाः अवश्यं ज्ञातव्याः भवन्ति। ते च पदविभागः, अन्वयः, अन्वयार्थः, तात्पर्यार्थः। आद्ययोः द्वयोः इत्युक्ते अत्र पदविभाग अनन्तरम् अन्वयः द्वयोः विषये परिचयः एतावता एव भवद्भिः प्राप्तः। पदविभागकरणस्य अन्वयक्रमेण तेषां लेखनस्य च पश्चात्
प्रत्येकं शब्दस्य अर्थः चिन्तनीयः अस्ति। इदानीं गद्यं वा पद्यं वा भवतु, सन्धिविच्छेदं कृत्वा पृथक् पृथक् पदानि वयं लिखामः। अनन्तरं तत्र विद्यमानपदानाम् अर्थज्ञानं नास्ति चेत् अग्रे वयं कथं गन्तुं शक्नुमः? अतः तदेव अन्वयार्थः। अत्र वाक्ये अथवा पद्ये विद्यमान एकैकपदस्य अर्थज्ञानं तदेव अन्वयार्थः। यदा अन्वयार्थः भवति तदनन्तरमेव श्लोके कविः किं वक्तुम् इच्छति, भावः कः इति वयं ज्ञातुं शक्नुमः। तदेव तात्पर्यार्थः, तस्य तात्पर्यम् इति वदामः। अथवा भगवान् श्रीकृष्णः श्लोके किं वक्तुम् इच्छति तदेव तात्पर्यम्। अस्तु, अयम् अंशः अन्वयार्थः। पदानां विषये पद अर्थज्ञानम् एव अन्वयार्थः। अन्वयार्थज्ञानेन पद्यस्य भावं वयं पूर्णतः अवगन्तुं शक्नुमः। सः तात्पर्यार्थः इति उच्यते। अतः एक अन्वयार्थः अस्ति। अन्वयार्थः इत्युक्ते पदानां कोशे यथा दत्तमस्ति तस्य अर्थः, तदेव अन्वयार्थः। किन्तु तात्पर्यम् इत्युक्ते पूर्णश्लोकं पठित्वा किं वयम् अवगच्छामः, अथवा ऋषिः किं वक्तुम् इच्छति, तस्य भावः वा अथवा विषयः वा अथवा अनुग्रहः वा किम् इति यदा वयम् अवगन्तुं शक्नुमः तदेव तात्पर्यार्थः। अस्तु, अन्वये विशेषः। अन्वयकरणार्थम् आदौ पद्ये क्रियापदं किम् इति ज्ञातव्यम् इति पूर्वमेव उक्तं। यावत्पर्यन्तं वयं गद्यविषये किञ्चित् अभ्यासः अभवत्, इदानीं पद्यविषये पश्यामः। केषुचित् पद्येषु द्वित्राणि क्रियापदानि भवेयुः। तत्र कदाचित् तावन्ति वाक्यानि भवितुम् अर्हन्ति, कदाचित् एकं क्रियापदं प्रधानम्, अन्यानि क्रियापदानि अप्रधानानि भवितुम् अर्हन्ति। तदेव पेण्डेण्ट् इव तिष्ठन्ति, सब क्लास, मेन क्लास, सब क्लास। तदा प्रधानक्रियापदं किम् इति अभिज्ञातव्यम्। मेन क्लास किं, पेण्डेण्ट् किम् इति अस्माभिः ज्ञातव्यम्। अप्रधानानि क्रियापदानि तस्य अङ्गभूतानि एव भवितुम् अर्हन्ति। प्रधानवाक्यं भवति, तत्र अन्य सब क्लासस् भवितुम् अर्हन्ति एव। तन्नाम तेषामपि कर्तृकर्मादिकं भवितुम् अर्हति। एक सब क्लास भवति, तत्रापि कर्ता भवति, कर्म भवति, सर्वं भवति एव तत्रापि। तत्र सर्वेषामपि मेलनेन एकमेव मुख्यं वाक्यं सिद्धं भवति। सर्वं मिलित्वा एका सूचना एव मिलति। अस्तु, पद्ये विद्यमानानि पदानि विभक्तिशः योजनीयानि। समानविभक्त्यन्तेषु प्रायः एकं विशेष्यं भवति, अन्यानि तस्य विशेषणानि भवन्ति। क्रियापदम् उद्दिश्य केन कया इति प्रश्नः कृतश्चेत् तृतीयविभक्त्यन्तं पदं मिलति। कदा मिलति? केन कया इति प्रश्नः क्रियते चेत् तृतीयान्तपदं मिलति। कस्मै कस्य इति प्रश्नः कृतश्चेत् चतुर्थी विभक्त्यन्तं पदं मिलति। कस्मात् कस्याः इति प्रश्नः कृतश्चेत् पंचमी विभक्त्यन्तं पदं मिलति। क्रियापदम् उद्दिश्य किं कृत्वा इति प्रश्ने कृते त्वान्तम् अथवा लेबन्तं पदं मिलति। अत्र त्वान्तम् अथवा लेबन्तं पदं किम् इति ज्ञातुं कीदृशप्रश्नः, किं कृत्वा इति प्रश्नः करणीयः। किं
कर्तुम् इति प्रश्ने कृते तुमन्तं पदं मिलति। किं कर्तुम् इच्छति? पठितुम् इच्छति। अस्तु, पद्ये संबोधनपदं यदि भवति तर्हि तत् आदौ लेखनीयम्। आदौ संबोधनं भवति। अर्जुन, सामान्यतया वयं द्रष्टुं शक्नुमः श्लोकेषु अपि संबोधनम् इत्युक्ते आरम्भे भवति। यदि पद्ये क्रियापदमेव न निर्दिष्टं, क्रियापदमेव नास्ति, तर्हि अस्ति इत्यस्य अथवा भवति इत्यस्य अध्याहारः करणीयः। यदा क्रियापदं नास्ति चेत् अस्ति इति वयमेव दद्मः, तदेव अध्याहारः, अथवा भवति इति एक क्रियापदं वयं दद्मः। यदि पद्ये क्रियापदमेव न निर्दिष्टं तर्हि अस्ति इत्यस्य भवति इत्यस्य वा क्रियापदस्य अध्याहारः करणीयः। अध्याहारः इत्युक्ते तत्र न उक्तं, वयम् अत्र पूरयामः, तदेव अध्याहारः। एतान् अंशान् मनसि निधाय अधुना उदाहरणत्वेन एकस्य पद्यस्य अन्वयरचनां करवाम। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। बहु परिचित श्लोकः। पदविभागः। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रम् अकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। क्रियापदं वन्दे। द्वितीया विभक्त्यन्तानि पदानि अत्र लिखितानि सन्ति। व्यासं वसिष्ठनप्तारं पौत्रम् अकल्मषं पराशरात्मजं शुकतातं तपोनिधिम् इति द्वितीया विभक्त्यन्त पदानि अत्र सन्ति। अनन्तरं षष्ठी विभक्त्यन्तं पदं शक्तेः। अस्य पौत्रः इत्यनेन अन्वयः। अस्तु, अन्वयरचना। वन्दे। कं वन्दे? व्यासं वन्दे। कीदृशं व्यासं वन्दे? वसिष्ठनप्तारं व्यासं वन्दे। पुनः कीदृशं वन्दे? पौत्रं वन्दे। कस्य पौत्रं? शक्तेः पौत्रं। पुनः कीदृशं वन्दे? अकल्मषं। पुनः कीदृशं वन्दे? पराशरात्मजं। पुनः कीदृशं वन्दे? शुकतातं। पुनः कीदृशं वन्दे? तपोनिधिम्। अन्वयः वसिष्ठनप्तारं शक्तेः पौत्रं पराशरात्मजम्, आत्मजम् इत्युक्ते पुत्रः, शुकतातं, शुकस्य पिता, शुकतातम् अकल्मषं तपोनिधिं व्यासं वन्दे। एतदेव वसिष्ठनप्तारं शक्ते पौत्रं पराशरात्मजं शुकतातम् अकल्मषं तपोनिधिं व्यासं वन्दे एकः वाक्यरीत्या अत्र अस्ति। एतानि पदानि एव अत्र श्लोके अस्ति, किन्तु भिन्नरीत्या अत्र उक्तानि सन्ति। कारणं तत्र छन्दस् कारणात् ईदृशं भवति। तदा एव एक श्लोकस्य उच्चारणसमये एक कम्पनं भवति। तन्निमित्तम्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति। तात्पर्यम् अन्वयः वयं दृष्टवन्तः। वसिष्ठनप्तारं शक्ते पौत्रं पराशरात्मजं शुकतातम् अकल्मषं तपोनिधिं व्यासं वन्दे। तात्पर्यं व्यासमहर्षिः वसिष्ठस्य नप्ता, शक्तिमहर्षेः पौत्रः, पराशरस्य पुत्रः, शुकमहर्षेः पिता। सः कल्मषरहितः। सः कल्मषं, कल्मषम् इत्युक्ते पोल्यूशन्, मनसि वा अथवा शरीरे वा किमपि भवतु, सः कल्मषरहितः। तपोनिधिश्च तम् अहं नमस्करोमि। अनेनैव क्रमेण एतस्य पद्यस्य अन्वयरचनां कुरुत। तत्र अस्माकं कृते दत्तमस्ति। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्।
बहु सुलभ श्लोकः भवन्तः कृत्वा अभ्यासं कुर्वन्तु लघूनां पदानां यथा तथा महतां पद्यानाम् अपि अन्वयरचना अनेन एव क्रमेण करणीया केवलं लघु श्लोक इति न बृहत् श्लोकः भवति चेत् अपि ईदृशक्रमेण अन्वयः करणीयः उदाहरणं दर्श्यते प्रथमवयसि पीतं तोयमल्पं स्मरन्तः शिरसि निहितभाराः नारिकेला नराणाम् उदकम् अमृतकल्पं दद्युराजीवितान्तं न हि कृतमुपकारं साधवो विस्मरन्ति बृहत् श्लोकः अत्र पदविभागं कुर्मः प्रथमवयसि पीतं तोयम् अल्पं स्मरन्तः शिरसि निहितभाराः निहित इत्युक्ते प्लेस्ड् इदानीम् एकः नारिकेलवृक्षः अस्ति चेत् तस्य शिरसि एव नारिकेलफलानि सन्ति भार बृहत् बहु फलानि भवन्ति अतः शिरसि भारः भवति अतः निहित इत्युक्ते प्लेस्ड् निहितभाराः अर्थं नारिकेलाः नराणाम् उदकम् अमृतकल्पम् अमृतकल्पम् अमृत इव कल्पितं जलम् उदकम् अमृतकल्पं दद्युः आजीवितान्तं न हि कृतम् उपकारं साधवः विस्मरन्ति इदानीं सन्धिविच्छेदं कृत्वा एकैकपदं पृथक् अत्र लिखितमस्ति क्रियापदे क्रियापदं क्रियापदद्वयम् अस्ति इति क्रियापदे इति लिखितमस्ति दद्युः विस्मरन्ति इति क्रियापदद्वयम् अस्ति अस्मिन् श्लोके प्रथमविभक्तिः स्मरन्तः निहितभाराः नारिकेलाः साधवः द्वितीयाविभक्तिः पीतं तोयम् अल्पम् उदकम् अमृतकल्पम् आजीवितान्तं कृतम् उपकारं सप्तमी विभक्तिः प्रथमवयसि शिरसि षष्ठी विभक्तिः नराणां क्रियापदं दद्युः के दद्युः नारिकेलाः दद्युः कदा दद्युः जीवितान्तं दद्युः अंतिम जीवनस्य अन्तिमपर्यन्तं दद्युः केषां दद्युः नराणां दद्युः कीदृशाः नारिकेलाः निहितभाराः नारिकेलाः अत्र नारिकेलः इत्युक्ते वृक्षः नारिकेलवृक्षः नारिकेलम् इत्युक्ते पदं फलं नारिकेलं फलं नारिकेलफलं नारिकेलः इत्युक्ते नारिकेलवृक्षः कुत्र निहितभाराः शिरसि निहितभाराः किं कुर्वन्तः नारिकेलाः स्मरन्तः नारिकेलाः किं स्मरन्तः तोयं स्मरन्तः तोयम् इत्युक्ते जलं कीदृशं तोयं स्मरन्तः अल्पं तोयं स्मरन्तः यदा नारिकेलवृक्षस्य आरोपणं भवति तदा किञ्चित् किञ्चित् जलं वयं दद्मः किल तावदेव अनन्तरं कथं भूतं तोयं स्मरन्तः पीतं तोयं स्मरन्तः कथं भूतं पीतं यदा इक्तपदम् अस्ति चेत् तस्य अवगमनार्थं कथं भूतम् इति प्रश्नः क्रियते कदा पीतं प्रथमवयसि पीतं नारिकेलाः किं दद्युः उदकं दद्युः कीदृशम् उदकं दद्युः अमृतकल्पम् अमृतमिव कल्पितम् अमृतकल्पम् उदकं दद्युः
न हि विस्मरन्ति अन्य एक क्रियापदं न हि विस्मरन्ति क्रियापदं के न विस्मरन्ति यदा नञ्जि अस्ति नञ्जि इत्युक्ते नकारः अस्ति तद् सर्वदा क्रियापदानां पूर्वं तद् स्थापयामः विस्मरन्ति के विस्मरन्ति न विस्मरन्ति के न विस्मरन्ति के न विस्मरन्ति साधवः न हि विस्मरन्ति साधवः किं न विस्मरन्ति उपकारं न विस्मरन्ति कथं भूतम् उपकारं कृतम् उपकारं कथं भूतम् इति प्रश्नम् अस्माकं कृते किं बोधयति इति कृतम् इति त्वान्तं पदं बोधयति अन्वयः प्रथमवयसि पीतम् अल्पं तोयं स्मरन्तः शिरसि निहितभाराः नारिकेलाः नराणाम् अमृतकल्पम् उदकम् आजीवितान्तं दद्युः साधवः कृतम् उपकारं न हि विस्मरन्ति तत्र किमपि सन्देहः अस्ति वा अस्तु अग्रे पठामः तात्पर्यं मनुष्याः नारिकेलसस्यानि आरोपयन्ति कञ्चित् कालं यावत् तेभ्यः जलं च यच्छन्ति तानि सस्यानि यदा वृक्षाः भवन्ति तदा ते नारिकेलवृक्षाः पूर्वं मनुष्यैः दत्तम् अल्पमपि जलं स्मरन्तः शिरसा महान्तं भारं वहन्तः अमृत समानं जलं तेभ्यः आजीवनं यच्छन्ति तत्पुरुषाः अन्यैः कृतम् अल्पमपि उपकारम् आजीवनं न विस्मरन्ति इत्येव श्लोकस्य तात्पर्यः अन्वयरचनायाम् अन्येपि विशेषाः न इत्येतत् अभावार्थकम् अव्ययं न तस्य अन्वयः क्रियापदेन एव भवति अतः क्रियापदेन सह तद् योजयित्वा एव प्रश्नः करणीयः पद्ये यदि तदा तु एव हि अपि च इत्यादीनि अव्ययानि भवन्ति तर्हि अर्थानुगुणं तानि अन्यशब्दैः सह योजनीयानि तेषां कृते पृथक् एक प्रश्नकरणम् इति न आवश्यकम् पद्ये यदि युक्तप्रत्ययान्तं रूपं भवति तर्हि तद् उद्दिश्य प्रश्नकरणे कथं भूतः इति शब्दस्य प्रयोगः क्रियते पद्ये यदि शत्रुप्रत्ययान्तं रूपं भवति तर्हि तेन सह किं शब्दस्य प्रयोगेन प्रश्नः करणीयः यथा स्मरन्तः किं कुर्वन्तः स्मरन्तः इति उत्तरं मिलति उदाहरणं द्वितीय उदाहरणं कल्वाटो दिवसेश्वरस्य किरणैः संतापितो मस्तके वाञ्छन्ने देशमनतापं विधिवशात् तालस्य मूलं गतः तत्राप्यस्य महाफलेन पतता भग्नं सशब्दं शिरः प्रायो गच्छति यत्र भाग्यरहितस्तत्रैव यान्त्यापदः इति एकः श्लोकः अस्ति पदविभागं कुर्मः कल्वाटः दिवसेश्वरस्य दिवस ईश्वरः इत्युक्ते सूर्यः अतः सूर्यस्य इति अर्थे भवति दिवसेश्वरस्य किरणैः संतापितः मस्तके वाञ्छन् देशम् अनातपम् अनातपं विधिवशात् तालस्य मूलं गतः तत्र अपि अस्य महाफलेन पतता भग्नं सशब्दं शिरः प्रायः गच्छति यत्र भाग्यरहितः तत्रैव यान्ति आपदः आपदौ आपदः बहुवचनं क्रियापदानि
गतः भग्नं गच्छति यान्ति। अत्र पश्यामः चेत् गच्छति तो क्रियापदं, यान्ति अपि क्रियापदं, किन्तु गतः साक्षात् क्रियापदं नास्ति। तादृशमेव भग्नं सर्वम् इक्तरूपं, साक्षात् क्रियापदं नास्ति, किन्तु नामपदम् इति गणना मध्ये भवति। किन्तु अत्र क्रियया प्रभवान्वितः। आङ्ग्लभाषायां जरण्ड् इति वदति किल, तदेव। इदानीं गतः अपि नामपदं, रामः अपि नामपदं, समानरीत्या तिष्ठति वा? रामः, लक्ष्मणः, अनन्तरं वृक्षः, तडागः, फलं, नामपदमेव। गतः, गता, गतं सर्वं नामपदमेव, किन्तु द्वयोः मध्ये भेदः अस्ति। गतः मध्ये गमनक्रियायाः फोर्स् अस्ति, अतः एतद् क्रियापदम् इति अत्र गणनां कृत्वा अत्र योजितमस्ति। साक्षात् क्रियापदं नास्ति, तथापि क्रिया फोर्स् अस्ति, जरण्ड्। आङ्ग्लभाषायां जरण्ड् इति वदामः। अस्तु, अनन्तरं प्रथमाविभक्तिः कल्वाटः, सन्तापितः, वाञ्छन्, शिरः, भाग्यरहितः, आपदः। द्वितीयाविभक्ति देशम्, अनातपम्, आतपम्, अनातपं, मूलं। तृतीयाविभक्तिः किरणैः महाफलेन पतथा। पंचमी विभक्तिः विधिवशात्। षष्ठी विभक्तिः महोदय, खल्वाटः इत्युक्ते? खल्वाटः इत्युक्ते बाल्ड्। ओ अस्तु, पुरुषाणां विषये भवति एतद्। क्षम्यतां, मया पूर्वमेव वक्तव्यम् आसीत्, अहं विस्मृतवान्। खल्वाटः इत्युक्ते बाल्ड् पर्सन्। षष्ठी विभक्तिः दिवेश्वरस्य, तालस्य, अस्य। सप्तमी विभक्तिः मस्तके। अव्ययानि तत्र, अपि, प्रायः, तत्र एव। क्रियाविशेषणं सशब्दम्। अन्वयरचना गतः। गतः अत्र युक्तरूपमेव गतः, क्रियावाचकं। कः गतः? कल्वाटः गतः। एकः मनुष्यः, तस्य शिरसि केशाः न सन्ति, केशाः न सन्ति, अथवा सन्ति चेत् अपि अत्र कुत्रापि किञ्चित् भवति। कीदृशः कल्वाटः? सन्तापितः कल्वाटः। कैः सन्तापितः? किरणैः, सूर्यकिरणैः सन्तापितः। सन्तापितः इत्युक्ते इदानीं शूड्। यदा इदानीन्तनकाले बहिः गच्छति चेत् छत्रस्य आवश्यकता अस्ति। छत्रं विना गच्छामः चेत् शिरसि केशाः भवन्ति चेदपि अति उष्णः भवति एव। अस्तु, किरणैः कुत्र सन्तापितः? मस्तके सन्तापितः। कल्वाटः किं कुर्वन् गतः? वाञ्छन् गतः, इच्छन् गतः। कं वाञ्छन् गतः? देशं वाञ्छन् गतः, क्षेत्रम् अथवा स्थलं वाञ्छन् गतः। कं देशं वाञ्छन् गतः? कीदृशं देशं वाञ्छन् गतः? अनातपं देशं वाञ्छन् गतः। किमपि एकः वृक्षः भवति चेत् तद् वृक्षस्य अधः तापः न भवति किल। अनातपं देशं वाञ्छन् गतः। कुत्र गतः? मूलं गतः। कस्य मूलं? तालस्य मूलं। समीपे अन्यवृक्षः न आसीत्, एकः तालवृक्षः आसीत्। अस्तु भवतु, तत्र सः गतवान्। कस्मात् गतः? विधिवशात् गतः। भग्नं, पुनः एकः क्रियावाचकं, युक्त एव क्रियावाचकं। किं भग्नं? शिरः भग्नं। शिरः एक नपुंसकलिङ्गपदम्, अतः भग्नम् इति नपुंसकलिङ्गरूपं। भग्नः, भग्ना, भग्नं। कस्य शिरः? भग्नम् इत्युक्ते किम्? भग्नम् इत्युक्ते किम्? विभज्यम्। किमपि नारिकेलफलं स्वीकरोतु, अधः स्थापयतु, अधः वेगेन अत्र पातयतु,
किं भवति नारिकेलफलस्य भग्नं भवति भग्नं भवति अस्तु अस्तु धन्यवादः अनन्तरम् इदानीं पश्यतु कस्य शिरः अस्य शिरः अत्र कल्वाटस्य शिरः कथं भग्नं सशब्दं भग्नं शब्दं कुर्वन् शिरः भग्नं जातं केन भग्नं महाफलेन भग्नं कीदृशेन फलेन पतता महाफलेन भग्नं जातं गच्छति पुनः एक क्रियापदं कः गच्छति भाग्यरहितः गच्छति यस्य भाग्यं नास्ति सः गच्छति यान्ति क्रियापदं कः यान्ति आपदः यान्ति आपद् आपदः बहुवचनरूपम् आपदः यान्ति कुत्र यान्ति तत्र यान्ति यत्र भाग्यरहितः गच्छति अतः भाग्यरहितः यत्र गच्छति तत्र आपदः गच्छन्ति अनन्तरं कथं यान्ति प्रायः यान्ति प्रायः सर्वदा इति न प्रायः यान्ति अन्वयः कल्वाटः दिवसेश्वरस्य किरणैः मस्तके सन्तापितः अनातपं देशं वाञ्छन् इच्छन् तालस्य मूलं गतः तालवृक्षस्य मूलं गतः तालवृक्षस्य अधः गतः तत्रापि पतता महाफलेन अस्य शिरः सशब्दं भग्नं जातं प्रायः भाग्यरहितः यत्र गच्छति तत्र एव आपदः यान्ति तात्पर्यं कश्चन कल्वाटः सूर्यकिरणैः शिरसि वृषं सन्तापितः अभवत् सः आतपरहितं स्थानम् इच्छन् विधिवशात् कस्यचित् तालवृक्षस्य मूलं गतवान् तदा एव तस्य शिरसि तस्य वृक्षस्य महाफलं किञ्चन अपतत् येन कल्वाटस्य शिरः सशब्दं भग्नं जातं प्रायेण भाग्यरहितः यत्र गच्छति तत्रैव आपदः अपि गच्छन्ति अन्वयरचनायाम् अन्येपि विशेषाः यत्र तत्र यावत् तावत् यदा तदा इत्यादीनि नित्यसम्बन्धीनि पदानि यत्र तत्र यावत् तावत् यदा तदा इत्यादीनि नित्यसम्बन्धीनि पदानि तेषां प्रयोगेण द्वयोः वाक्ययोः एकवाक्यत्वेन योजनं क्रियते यथा यत्र भाग्यरहितः गच्छति तत्र आपदः यान्ति विशेषसूचना प्रतिपदम् उद्दिश्य अनेन क्रमेण प्रश्नं कृत्वा उत्तरं प्राप्नुवन्तः अन्वयं रचयामः यत् इयं पद्धतिः एषा पद्धतिः आकाङ्क्षा पद्धतिः इति उच्यते एतदेव आकाङ्क्षा पद्धतिः प्रश्नं पृष्ट्वा उत्तरं प्राप्य अत्र लिखित्वा पुनः प्रश्नं पृष्ट्वा उत्तरं प्राप्य अत्र लिखित्वा एकैकं यदा पज़ल् इव पूरयित्वा एकवाक्यरचना यदा भवति तस्य एक नाम अस्ति आकाङ्क्षा पद्धति इति गीताप्रवेशस्य द्वितीयभागे गीताश्लोकानाम् आकाङ्क्षापद्धत्या अन्वयरचना एव प्रधानतया दत्ता अस्ति अत्र अन्वयरचना अत्र गीताप्रवेश द्वितीयपुस्तके वयं द्रष्टुं शक्नुमः अत्र उदाहरणार्थं वयं दृष्टवन्तः पत्राचार मध्ये अपि श्लोकानाम् अन्वयरचना वयं ईदृशं कृतवन्तः आकाङ्क्षापद्धतिद्वारा वयं कृतवन्तः अत्र किमपि सन्देहः अस्ति वा पाठः समाप्तः किमपि सन्देहः अस्ति वा अत्र अस्मिन् पाठे अस्ति चेत् पृच्छतु नो चेत् अग्रे एक परिशिष्टम् अस्ति कठपयादिसंख्या इति तद् वयं पठामः अस्तु कठपयादिसंख्या सुतपदम् इति अहं चिन्तयामि नो चेत् इदानीं शृण्वन्तु कठपय सर्वं पूर्वम् अस्माकं ऋषिजनाः एतद्
अल्जेब्रा अथवा गणितशास्त्रे निपुणाः आसन् अस्माकं जनाः। ते संख्यां श्लोकरूपेण लिखितवन्तः। अथवा एकपदं वदामः चेत् तस्य कोड् इव अत्र संख्या भवति, एकैकपदस्य संख्या भवति। एकवाक्यं भवति चेत् तस्य वाक्यस्य संख्या भवति, एक अक्षरम् अस्ति चेत् तस्य संख्या भवति। अतः संख्याम् आधारीकृत्य अत्र सूचना, संख्यासूचना पद्धतयः आसन्। अत्र एका पद्धतिः एव कटपयादिसंख्यापद्धतिः। अत्र कटपय आदि इक् इट् इप् इय् एकैक व्यञ्जनस्य संख्या एकम्, अतः एव कटपयादि। क तस्य संख्या एकः। क इत्युक्ते इक् एव, स्वराणां संख्या पूज्यं। पूज्यम् इत्युक्ते क इत्युक्ते 10 इति न, अकारः तस्य ग्रहणमेव न भवति। स्वराणां संख्याविषये ग्रहणं न भवति। क इत्युक्ते एक, का अपि एक, कि अपि एक, कु अपि एक, कृ अपि एक, कै अपि एक, कौ अपि एक। किमपि पदे कौ इति अस्ति चेत् तदपि एक एव संख्या, क इति अस्ति चेदपि एक संख्या, का इति चेत् तस्य एक संख्या एव भवति, एक इति 1। तादृशमेव टकारस्य एक, अनन्तरं पकारस्य एक, यकारस्य एक, अन्य तद् हलानां व्यञ्जनानां क्रमशः अत्र संख्या भवति। का वर्गः, चा वर्गः, टा वर्गः, ता वर्गः। स्वराणां तु संख्या एव नास्ति इति अहम् उक्तवान्। इदानीम् एतत् टेबल् वयं पश्यामः चेत् स्पष्टं भवति एव। पठामः। पुरा भारते गणितस्य प्राधान्यम् आसीत्। तस्य श्लोकरूपेण प्रतिपादनं भवति स्म। तदर्थं संख्यानां प्रतिपादने केचन क्रमाः आविष्कृताः। तेषु कटपयादिसंख्या कश्चित् क्रमः। ककारादीनाम् एवं प्रकारेण संख्या निर्दिष्टा वर्तते। उदाहरणं क वर्गः, क ख ग घ ङ पञ्च भवति किल। क मध्ये क तो एक, कटपयादि क एक, अनन्तरं ख द्वितीय, ख इत्युक्ते 2 इति अर्थे, घ 3, ख ख। किमर्थं वयं तु उच्चारणार्थं अकारयुक्तं वदामः, किन्तु साक्षात् कटपयादिसंख्या मध्ये केवलं व्यञ्जनानामेव ग्रहणं भवति। इग् 4, अनन्तरम् इङ् 5, तदनन्तरम् अग्रिम च वर्गः, च 6, च 7, इझ् 8, झ 9, अनन्तरम् ञ् अनुनासिके तस्य शून्यं भवति। 10 इति संख्या न भवति। 9 अनन्तरं संख्या शून्यं भवति। अनन्तरम् इट्, कटपयादि मध्ये इट् एक, पुनः एक मध्ये आरम्भं करोतु। ट ठ ढ ढ ण पर्यन्तं 5, अनन्तरं थ थ ध न पर्यन्तम्, अत्र ध पर्यन्तं 9, अनन्तरं न पूज्यं भवति। 10 न भवति, तत् पूज्यं भवति। अनन्तरं प, कटपयादि प एकम्, अनन्तरं फ फ ब भ म 5 भवति। या भवति चेत् तत्र पुनः षड् इति न भवति। कारणं किं? कटपयादि इति उक्तं। या आदि अक्षरं स्वीकरोति, आदि संख्यां स्वीकरोति इत्यर्थे। अतः पुनः यकारस्य एकं भवति, अनन्तरम् एकं भवति, या र ल व 4 भवति, अनन्तरं व 4, अनन्तरं श 5, ष 6, त 7, ह 8। केवलं स्वराः तु किमपि संख्या नास्ति। अत्र ककारादीनाम् अक्षराणाम् एकैकसंख्यां प्रकल्प्य पदनिर्माणं क्रियते। एतदनुसारेण शतादिसंख्याबोधनार्थं किञ्चित् पदं प्रकल्प्यते। इक् इट् इप् इय् एतानि व्यञ्जनानि एकसंख्याङ्कितानि, 1 इति संख्या।
क ठ फ ऋ एतानि व्यञ्जनानि द्वे संख्याङ्कितानि। ततः क्रमेण अन्यानि व्यञ्जनानि संख्यान्तरेण अंकितानि। पितृप्रष्टु संख्या क्रमेण अंकितानि। अतः अस्य क्रमस्य नाम कठपयाति संख्या इति। स्वरस्य योगे सति व्यञ्जनानां संख्यान्तरबोधकत्वम् इत्युक्ते संख्यासम्बन्धः विषये किमपि परिवर्तनं नास्ति। केन कारणेन परिवर्तनं नास्ति? अत्र अच् स्वराक्षराणां अत्र बन्धनकारणात् अथवा स्वरयुक्त व्यञ्जनं भवति चेत् स्वरकारणात् अत्र किमपि परिवर्तनं न भवति। उदाहरणार्थं या एक, या अपि एक, इ एक, यु एक, सर्वम् एक एव, यव् सर्वम् एक एव संख्या भवति एकारस्य। यथा य, या, इ सर्वम् एक संख्या भवति। संयुक्ताक्षरे अन्तिमः व्यञ्जनवर्णः संयुक्ताक्षरं भवति चेत्, संयुक्ताक्षरम् इत्युक्ते अच्चिरहित स्वररहित व्यञ्जनानां सङ्घटनं संयुक्ताक्षरम् इति वदामः। अत्र द्वित्री भवति चेत् किं कुर्मः? प्रश्नः भवति। उत्तरम् अन्तिमव्यञ्जनस्य एव संख्या स्वीकरणीया। पूर्व सर्वं तस्य उपस्थितिः भवति चेदपि अत्र किमपि कार्याय न भवति। संयुक्ताक्षरे अन्तिमः व्यञ्जनवर्णः परिगणनीयः। यथा प्रघ्र इति एकं पदम् अस्ति चेत् इप् इप् गिर् सर्वम् अत्र अन्ते र अस्ति, तस्य एव संख्या। रेपस्य संख्या तु द्वे, अतः द्वे इति एव भवति। प्रघ्र इत्युक्ते द्वे इति एव भवति। कानिचन उदाहरणानि प्रदर्श्यन्ते। महाभारत इति शब्दो वर्तते। तत्र 5 अक्षराणि सन्ति। तेषु म, महाभारतमध्ये म इम् एव स्वीकरणीयम्। इम् अत्र पञ्चम संख्या 5। म हा अकारः 8, हा भवतु, ह भवतु, हु भवतु, हि भवतु सर्वम् 8 एव। 8 अनन्तरं बा, महाभारतं बा, बा 4, अनन्तरं रेपः 2, थ 6 संख्या इति लिखामः चेत् 5, 8, 4, 2, 6 इति मिलति। किन्तु संख्या एषा न। संख्यानां वामतो गतिः इति अस्ति। अतः ऊर्ध्ववत् पठनीयम् इति नियमात् कथं पठनीयं? 6, 2, 4, 8, 5 इति एव संख्या प्राप्यते। स्पष्टं? यद्यपि यथा एकैक अक्षरम् उद्दिश्य वयम् अत्र संख्यापदं लिखामः, संख्यां लिखामः, संख्यापदं न, संख्यां लिखामः। पठनसमये ऊर्ध्ववत् पठनीयं, रैट् टु लेफ्ट् पठनीयं, तदेव संख्या भवति। अत्रापि पश्यतु, 25 इति वयं वदामः, किन्तु लिखामः कथं? 25 लिखामः। पठनसमये अन्ते यत् अस्ति तदेव पठामः। 5 एव अन्ते अस्ति, 25 इति पठामः। रिवर्स् ऊर्ध्ववत् पठामः किल, अत्रापि तादृशस्थितिः अस्ति। पठनसमये रैट् टु लेफ्ट् पठनीयम्। यद्यपि लिखितम् अस्ति लेफ्ट् टु रैट् संख्या, पदं प्राप्य यथा पदम् अस्ति तदा वयं संख्यां लिखामः। किन्तु एतस्य संख्या का इति प्रश्ने जाते रैट् टु लेफ्ट् पठनीयम्। एषा महाभारत शब्दात् कटपयादि संख्याक्रमेण प्राप्ता संख्या। पुनः अन्य एक उदाहरणम् अस्ति। जय इति शब्देन ज 8 य 1 इति कटपयादि संख्याक्रमेण
अष्टादश सिद्ध्यति जय इत्युक्ते अष्टादश स्पष्टं यद्यपि ज आरम्भे अस्ति अष्ट अनन्तरम् एक पठनसमये अष्टादश रैट् टु लेफ्ट् पठनीयम् अन्तरेण इत्युक्ते वित् रेफरेन्स् टु अत्र किमपि सन्देहः अस्ति वा पाठः समाप्तः इदानीम् एक एव अस्ति तद्धितः तद्धितं विहाय सर्वेषां पाठः अभवत् अत्र किमपि सन्देहः अस्ति वा अन्येषां वदतु भगिनि अत्र कटपयादि मध्ये एकः सन्देहः अस्ति तत्र जय इति शब्दे वयं यदा तत्र कटपयादि उपयुज्य लिखामः चेत् तत्र 18 मिलति किन्तु 18 इति दत्तमस्ति चेत् तत्र पुनः डीकोडिङ्ग् कर्तुं न शक्नुमः वा 18 जय एव लेखनीयं जया लिखति चेदेव 18 अत्र अन्य एक अक्षरं यत् इत्युक्ते क इक् अपि एक भवति ज न द अपि 8 भवति किल तत्र कथं वयं जय इति एव तत्र भवितव्यं न यदा यत् रिवर्स् किञ्चित् कष्टं भवति यदा एक पदम् अस्ति चेत् तस्य संख्या मिलति अतः सामान्यतया श्लोकरूपेण संख्यां ते उक्तवन्तः इति अवगच्छतु एतत् सर्वम् अस्माकं सामर्थ्ये न भवति एतत् ऋषीणां सामर्थ्यविषयः किन्तु यद् डीकोडिङ्ग् कर्तुं वयं शक्नुमः अनन्तरं कटपदादिविषये अधिकज्ञानं प्राप्तुम् इच्छति चेत् अत्र गूगल् करोतु अनन्तरम् अस्माकं पुस्तकानि अपि भवन्ति कटपदादिसङ्ख्याविषये पुस्तकमपि अस्ति सर्वं पठतु अस्तु महोदय अनन्तरम् एतस्मिन् विषये अस्माकं मोहन् महोदयस्य ज्ञानम् अधिकमस्ति एक गणितपुस्तकमपि सः रचितवान् अस्ति गणित तस्मिन् समये सः उक्तवान् रामानुजवर्यस्य पुस्तकं किल न पुस्तकं अस्माकं भारतीय गणित परम्परा इति एकं पुस्तकं लिखितम् आसीत् तत्र पूर्णतया गणितस्य विषयान् अत्र दत्तम् अस्ति अस्माकं पुरातनगणितविषयः पूर्णतया अत्र शिक्षकाणां कृते वयं बोधितुं शक्नुमः इति एकं मेलनम् अभवत् गतशनिवासरे कार्यालये तस्मिन् समये मोहन् महोदयः उक्तवान् पुस्तकम् अपि मिलति एक कोर्स् अपि मिलति SPF मध्ये संस्कृत प्रमोशन फाउंडेशन मध्ये पुस्तकस्य नाम भगिनी भारतीय गणित अहं प्रेषयामि भारतीय गणित परम्परा अस्तु अस्तु तस्मिन् विषये अहं संस्कृत प्रमोशन फाउंडेशन संस्कृतभारत्याः एव एकः अङ्गः आम् महोदय अस्तु महोदय धन्यवादः तत्र मोहन् महोदय अस्ति तत्र ते किं कुर्वन्ति इत्युक्ते ईदृश अस्माकं गणित अनन्तरं शल्यशास्त्रम् अनन्तरम् एतद् अन्य चिकित्सा विषये वा सर्वविषये पद्धति अस्माकं पद्धतिविषये ते पुस्तकानि लिखन्ति एव आयुर्वेदः धनुर्वेदः नाट्यं नृत्यम् अस्माकं एतत् पुरातन ऋषीणां यत् ज्ञानम् इदानीं न दृश्यते तत्सर्वं पुनरागमनं ते कुर्वन्ति अस्तु महोदय धन्यवादः पुस्तकं मिलति भवती अतः सर्च् कर्तुमपि शक्नोति इति अहं चिन्तयामि आम् अस्तु महोदय अन्ये किमपि सन्देहः अस्ति वा मे मासे इतः परं वर्गः न भवति मे 4th 5th वर्गः न भवति 11th 12th न भवति 18th 19th अपि न भवति प्रायः 25-26 अन्तिमसप्ताहे भवितुम् अर्हति नो चेत् जून् मासे भवति इतोपि अस्माकं 4 वर्गाः एव आवश्यकाः तद्धितं पाठयितुं 4 वर्गाः आवश्यकाः तद् मिलति एव अस्माकं परीक्षा तु जुलै अन्तिम इदानीं वयं कुत्र स्मः एप्रिल् मासे स्मः
अतः एकमासक वर्गः न भवति चेदपि चिन्ता मास्तु। पश्यामि अन्तिमसप्ताहे भवितुमर्हति चेत् भवति, नो चेत् जून् मासे तदपि प्रशिक्षणात् पूर्वं वयं कुर्मः। अतः प्रशिक्षणात् पूर्वं वर्गद्वयं, प्रशिक्षणात् परं वर्गद्वयं किमपि भवतु, केवलम् आवश्यकता 4 वर्गाः एव। अस्तु, अन्य किमपि सन्देहः नास्ति चेत् वयं शान्तिमन्त्रं वदामः। अस्तु, शान्तिमन्त्रं वदतु भगिनि। आं महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ।